Today we will be chanting the Ayodhya Mahatmyam of Skanda Purana. This is a text which consists of 10 chapters detailedly describing the glory of Ayodhya, the city of Rama. Let us start chanting now. Shri Ganeshaya Namaha. Atha Ayodhya Mahatmyam Prarabhyate. Prathamodhyayah. Jayati Parasharasunuhu Satyavati Hridayanandano Vyasaha Yasyasya Kamalagalitam Vangmayamamritam Jagat Pibati. Narayanam Namaskritya Naram Chaiva Narottamam Devim Saraswatim Chaiva Tato Jayamudirayet. Vyasa Uvacha Himavadvasinas Sarve Munayo Veda Paragaha Trikalagnya Mahatmano Naimisharanyavasinaha Yorbudaranya Nirataha Dandakaranyavasinaha Mahendradirata Ye Vai Ye Cha Vindhya Nivasinaha Jambuvanarata Ye Cha Ye Godavari Vasinaha Varanasi Shrita Ye Cha Mathura Vasinasthatha Ujjayinyam Rata Ye Cha Prathama Shrama Vasinaha Dwaravati Shrita Ye Cha Badarya Shrayinastatha Mayapuri Shrita Ye Cha Kanti Nivasinaha Ye Te Chanye Cha Munayaha Sasishyaha Bahavo Malaha Kurukshetre Mahakshetre Satre Dvadasha Varshike Vartamane Cha Ramasya Kshitishasya Mahatmanaha Samagataha Samahutaha Sarve Te Munayo Malaha Sarve Te Shuddha Manaso Veda Vedanga Paragaha Tatra Snatva Yathanyayam Krutva Karma Japadikam Bharadvajam Puraskritya Veda Vedanga Paragam Asaneshu Vichitreshu Vrishyadishu Hyanukramat Upavishthah Kataschakruhu Nana Tirthashritastada Karmantareshu Satrasya Sukhasinah Parasparam Kathanteshu Tatastesham Muninam Bhavitatmanam Ajagama Mahatejas Tatra Suto Mahamatihi Vyasa Sishyah Puranagno Romaharshana Sanyakaha Tan Pranamya Yathanyayam Munin Upaviveshasaha Upavishto Yathanyayam Muninam Vachanena Saha Vyasa Sishyam Munivaram Sutam Vairo Maharshanam Tam Paprachur Munivara Bharadvajadayo Malaha Rishaya Uchuhu Tvattashruta Mahabhaga Nana Tirtha Shritah Katha Sarahasyani Sarvani Puranani Mahamate Sampratham Shrotumichhamaha Sarahasyam Sanatanam Ayodhyaya Mahapurya Mahimanam Gunojvalam
कीदृशी सा सदा मेऽध्यायोध्या विष्णुप्रिया पुरी आद्या सा गीयते वेदे पुरीणां मुक्तिदायिका संस्थानं कीदृशं तस्याः तस्यां के च महीभुजः कानि तीर्थानि पुण्यानि माहात्म्यं तेषु कीदृशम् अयोध्यासेवनानॄणां फलं स्यात् सूत कीदृशम् किं चरित्रं सूत तस्याः का नद्यः के च सङ्गमाः तत्र स्नानेन किं पुण्यं दानेन च महामते तत्सर्वं श्रोतुमिच्छामः त्वत्तः सूतगुणाधिक एतत्सर्वं क्रमेणैव तथ्यं त्वं वेत्थ साम्प्रतम् अयोध्याया महापुर्या माहात्म्यं वक्तुमर्हसि। सूत उवाच व्यासप्रसादाज्जानामि पुराणानि तपोधनाः सेतिहासानि सर्वाणि सरहस्यानि तत्त्वतः तं प्रणम्य प्रवक्ष्यामि माहात्म्यं भवदग्रतः अयोध्याया महापुर्या यथावत् सरहस्यकं विद्यावन्तं विपुलमतिदं वेदवेदाङ्गवेद्यं श्रेष्ठं शान्तं शमितविषयं शुद्धतेजो विशालं वेदव्यासं सततविनतं विश्ववैद्यैकयोनिं पाराशर्यं परमपुरुषं सर्वदाहं नमामि। ॐ नमो भगवते तस्मै व्यासायामित तेजसे यस्य प्रसादाज्जानामि ह्ययोध्यामहिमामहम्। शृण्वन्तु मुनयः सर्वे सावधानाः सशिष्यकाः माहात्म्यं कथयिष्यामि अयोध्याया महोदयम्। उदीरितमगस्त्याय स्कन्देन श्राविनारदात् अगस्त्येन पुरा प्रोक्तं कृष्णद्वैपायनाय तत् कृष्णद्वैपायनाच्चैतन्मया प्राप्तं तपोधनाः तदहं वक्ष्मि युष्मभ्यं श्रोतुकामेभ्य आदरात्। नमामि परमात्मानं रामं राजीवलोचनम् अतसी कुसुमश्यामं रावणान्तकमव्ययम्। अयोध्या सा परा मेध्या पुरी दुष्कृतिदुर्लभा कस्य सेव्या च नायोध्या यस्यां साक्षात् हरिः स्वयं। सरयूतीरमासाद्य दिव्या परमशोभना अमरावती निभा प्रायः श्रिता बहुतपोदनैः। हस्त्यश्वरथपत्याढ्या सम्पदुच्चा च संस्थिता प्राकाराढ्यप्रतोलीभिः तोरणैः काञ्चनप्रभैः। सानूपवेशैः सर्वत्र सुविभक्तचतुष्टया अनेकभूमिप्रासादा बहुभित्तिसुविक्रिया पद्मोत्फुल्लशुभोधाभिः वापीभिरुपशोभिता देवतायतनैर्दिव्यैः वेदघोषैश्च मण्डिता वीणा वेणुमृदङ्गादि शब्दैरुत्कृष्टतां गता शालैस्तालैर्नालिकेरैः पनसामलकैस्तथा तथैवाम्रकपित्थाद्यैः अशोकैरुपशोभिता आरामैर्विविधैर्युक्ता सर्वर्थुफलपादपैः। मालती जातिबकुल
पाटलीनागचम्पकैः करवीरैः कर्णिकारैः केतकीभिरलङ्कृता निम्बजम्भीरकदली मातुलिङ्गमहाफलैः लसच्चन्दनगन्धाढ्यैः नागरैरुपशोभिता देवतुल्यप्रभायुक्तैर्नृपपुत्रैश्च संयुता सुरूपाभिर्वरस्त्रीभिर्देवस्त्रीभिरिवावृता श्रेष्ठैः सत्कविभिर्युक्ता बृहस्पतिसमैर्द्विजैः वणिक्जनैस्तथा पौरैः कल्पवृक्षैरिवावृता अश्वैरुच्चैश्रवस्तुल्यैः दन्तिभिर्दिग्गजैरिव इति नानाविधैर्भावैः उपेतेन्द्रपुरी समा यस्यां जाता महीपालाः सूर्यवंशसमुद्भवाः इक्ष्वाकुप्रमुखाः सर्वे प्रजापालनतत्पराः यस्यास्तीरे पुण्यतो या कूजद्बहुविहङ्गमा सरयूर्नामतटिनी मानसप्रभवोल्लसा धर्मद्रवपरीता सा गर्घरोत्तमसङ्गमा मुनीश्वराश्रिततटा जागर्ति जगदुच्छ्रिता दक्षिणाच्चरणाङ्गुष्ठा निःसृता जाह्नवी हरेः वामाङ्गुष्ठान् मुनिवराः सरयूर्निर्गता शुभा तस्मादिमे पुण्यतमे नद्यौ देव नमस्कृते एतयोः स्नानमात्रेण ब्रह्महत्यां व्यपोहति तामयोध्यामथ प्राप्तो अगस्त्यः कुम्भोद्भवो मुनिः यात्रार्थं तीर्थमाहात्म्यं ज्ञात्वा स्कन्दप्रसादतः अगस्त्य तु पुनः सोऽपि कृत्वा यात्रां क्रमेण च यथोक्तेन विधानेन स्नात्वा संतर्प्यतान् पितॄन् पूजयित्वा यथा न्यायं देवताः सकला अपि सर्वाण्यपि च तीर्थानि नमस्कृत्य यथाविधि कृतकृत्योज्जितानन्दः तीर्थमाहात्म्यदर्शनात् अभूदगस्त्यो रूपेण पुलकांचितविग्रहः स त्रिरात्रं स्थितस्तत्र यात्रां कृत्वा यथाविधि स्तुवन् अयोध्यामाहात्म्यं प्रतस्थे मुनिसत्तमः तमायां तं विलोक्याशु बहुलानन्दसुन्दरम् कृष्णद्वैपायनो व्यासः पप्रच्छानन्दकारणम् व्यास उवाच कुतः समागतो ब्रह्मन् साम्प्रतं मुनिसत्तम परमानन्दसन्दोहः समभूत् साम्प्रतं तव कस्मादानन्दपोषोऽभूत् तव ब्रह्मन् वदस्व मे ममापि भवदानन्दात् प्रमोदो हृदि जायते अगस्त्य उवाच अहो महदथाश्चर्यं विस्मयो मुनिसत्तम दृष्ट्वा प्रभावं मेऽध्याभूत् अयोध्यायाः तपोधन तस्मादानन्दसन्दोहः समभून्मम साम्प्रतं तच्छ्रुत्वागस्त्यवचनं व्यासः प्रोवाच तं मुनिम् व्यास उवाच भगवन् ब्रूहि तत्त्वेन विस्तरात् स रहस्यकम् अयोध्याया महापुर्या महिमानं गुणादिकं
कः क्रमस्तीर्थयात्रायाः कानि तीर्थानि को विधिः किं फलं स्नानतस्तत्र दानस्य च महामुने एतत्सर्वं समाचक्ष्व विस्तराद्वदतां वर। अगस्त्य उवाच अहो धन्यतमा बुद्धिः तव जाता तपोधन दृश्यते येन पृच्छाते ह्ययोध्या महिमाश्रिता। अकारो ब्रह्म च प्रोक्तं यकारो विष्णुरुच्यते धकारो रुद्ररूपश्च अयोध्या नाम राजते। सर्वोपपातकैर्युक्तैः ब्रह्महत्यादिपातकैः नायोध्या शक्यते यस्मात् तामयोध्यां ततो विदुः। विष्णोराद्या पुरी येयं क्षितिं न स्पृशति द्विज विष्णोः सुदर्शने चक्रे स्थिता पुण्यकरी क्षितौ। केन वर्णयितुं शक्यो महिमास्य तपोधन यत्र साक्षात् स्वयं देवो विष्णुर्वसति सादरः। सहस्रधारामारभ्य योजनं पूर्वतो दिशि प्रतीची दिशि तथैव योजनं समतो वधिः। दक्षिणोत्तरभागे तु सरयूतमसावधिः। एतत्क्षेत्रस्य संस्थानं हरेरन्तर्गृहं स्थितं मत्स्याकृतिरियं विप्र पुरी विष्णोरुदीरिता। पश्चिमे तस्य मूर्धा तु गोप्रतारासिता द्विज। पूर्वतः पृष्ठभागो हि दक्षिणोत्तरमध्यमः। तस्यां पुर्यां महाभाग नाम्ना विष्णुहरिः स्वयं। पूर्वं दृष्टप्रभावोऽसौ प्राधान्येन वसत्यपि। व्यास उवाच भगवन् किं प्रभावोऽसौ योऽयं विष्णुहरिस्त्वया कीर्तितो मुनिशार्दूल प्रसिद्धिं गतवान् कथम्। एतत्सर्वं समाचक्ष्व विस्तरेण ममाग्रतः। अगस्त्य उवाच विष्णुशर्मेति विख्यातः पुराभूद्ब्राह्मणोत्तमः वेदवेदाङ्गतत्त्वज्ञो धर्मकर्मसमाश्रितः। योगध्यानरतो नित्यं विष्णुभक्तिपरायणः। स कदाचित् तीर्थयात्रां कुर्वन् वैष्णवसत्तमः अयोध्यामागतो विष्णुः साक्षात् वसेदिति चिन्तयन् मनसा वीरः तपः कर्तुं समुद्यतः। स वै तत्र तपस्तेपे शाकमूलफलाशनः। ग्रीष्मे पञ्चाग्निमध्यस्थो ह्यतपत्स महातपाः। वार्षिके च निरालम्भो हेमन्ते च सरोवरे स्नात्वा यथोक्तविधिना कृत्वा विष्णोस्तथार्चनं। वशीकृत्येन्द्रियग्रामं विशुद्धेनान्तरात्मना मनो विष्णौ समावेश्य विधाय प्राणसंयमम्। ओंकारोच्चारणाद्धीमान् हृदि पद्मं विकासयन् तन्मध्ये रविसोमाग्निमण्डलानि यथाविधि कल्पयित्वा हरिं मूर्तं यस्मिन् देशे सनातनं। पीताम्बरधरं विष्णुं शङ्खचक्रगदाधरं तं च पुष्पैः समभ्यर्च्य मनस्तस्मिन्निवेश्य च ब्रह्मरूपं हरिं ध्यायन् जपन् वै द्वादशाक्षरं। वायुभक्षस्थितस्तत्र विप्रस्त्रीन् वत्सरान् वसन्। ततो द्विजवरो ध्यात्वा स्तुतिं चक्रे हरेरिमां। प्रणिपत्य जगन्नाथं चराचरगुरुं हरिं। विष्णुशर्मा ततुष्टाव नारायणमतन्द्रितः
विष्णुशर्मोवाच प्रसीद भगवन् विष्णो प्रसीद पुरुषोत्तम प्रसीद देवदेवेश प्रसीद कमलेक्षण जय कृष्ण जयाचिन्त्य जय विष्णो जयाव्यय जय यज्ञपते नाथ जय विष्णोपते विभो जय पापहरानन्त जय जन्मजरापः नमः कमलनाभाय नमः कमलमालिने नमः सर्वेश भूतेश नमः कैटभसूदन नमस्त्रैलोक्यनाथाय जगन्मूल जगत्पते नमो देवाधिदेवाय नमो नारायणाय वै नमः कृष्णाय रामाय नमश्चक्रायुधाय च त्वं माता सर्वलोकानां त्वमेव जगतः पिता भयार्तानां सुहृन्मित्रं त्वं पितामहः त्वं हविस्त्वं वषट्कारस्त्वं प्रभुस्त्वं हुताशनः करणं कारणं कर्ता त्वमेव परमेश्वरः शङ्खचक्रगदापाणे मां समुद्धर माधव प्रसीद मन्दरधर प्रसीद मधुसूदन प्रसीद कमलाकान्त प्रसीद भुवनाधिप अगस्त्य उवाच इत्येवं स्तुवतस्तस्य मनोभक्त्या महात्मनः आविर्बभूव विश्वात्मा विष्णुर्गरुडवाहनः शङ्खचक्रगदापाणिः पीताम्बरधरोच्युतः उवाच स प्रसन्नात्मा विष्णुशर्मानमव्ययः श्रीभगवानुवाच तुष्टोऽस्मि भवतो वत्स महता तपसाधुना स्तोत्रेणानेन सुमते नष्टपापोऽसि साम्प्रतं वरं वरय विप्रेन्द्र वरदोऽहं तवाग्रतः नातप्ततपसा द्रष्टुं शक्यः केनाप्यहं द्विज विष्णुशर्मोवाच कृतकृत्योऽस्मि देवेश साम्प्रतं तव दर्शनात् त्वद्भक्तिमचलामेकां मम देहि जगत्पते श्रीभगवानुवाच भक्तिरस्त्वचला मे वै वैष्णवी मुक्तिदायिनी अत्रैवास्त्वचला मे वै जाह्नवी मुक्तिदायिनी इदं स्थानं महाभाग त्वन्नाम्नाख्यातिमेष्यति अगस्त्य उवाच इत्युक्त्वा देवदेवेशः चक्रेणोत्खाय तत्स्थलं जलं प्रकटयामास गाङ्गं पातालमण्डलात् जलेन तेन भगवान् पवित्रेण दयाम्बुधिः नीरजस्तु भूमितलं क्षणाच्चक्रे कृपावशात् चक्रतीर्थमिति ख्यातं ततः प्रभृति तद्विज जातं त्रैलोक्य विख्यातम् अगौघध्वंसकृच्छुभं तत्र स्नानेन दानेन विष्णुलोकं व्रजेन्नरः ततः स भगवान् भूयो विष्णुशर्मानमच्युतः कृपया परया युक्तः उवाच द्विजवत्सलः श्रीभगवानुवाच त्वन्नाम पूर्विका विप्र मन्मूर्तिरिह तिष्ठतु विष्णुहरीति विख्याता भक्तानां मुक्तिदायिनी अगस्त्य उवाच इति श्रुत्वा वचो विप्रो वासुदेवस्य बुद्धिमान् स्वनाम पूर्विकां मूर्तिं स्थापयामास चक्रिणः ततः प्रभृति विप्रेश शङ्खचक्रगदाधरः पीतवासाश्चतुर्बाहुर्नाम्ना विष्णुहरिस्थितः कार्तिके शुक्लपक्षस्य प्रारभ्य दशमी तिथिं पूर्णिमामवधिं कृत्वा यात्रा संवत्सरी भवेत् चक्रतीर्थे नरः स्नात्वा सर्वपापैः प्रमुच्यते बहुवर्षसहस्राणि
स्वर्गलोके महीयते। पितॄनुद्दिश्य यस्तत्र पिण्डान् निर्वापयिष्यति तृप्तास्तु पितरो यान्ति विष्णुलोकं न संशयः। चक्रतीर्थे नरस्नात्वा दृष्ट्वा विष्णुहरिं विभुं सर्वपापक्षयं प्राप्य नागपृष्ठे महीयते। स्वशक्त्या तत्र दानानि दत्त्वा निष्कल्मषो नरः विष्णुलोके वसेद्धीमान्। यावत् इन्द्राः 14 अन्यदापि नरस्तत्र चक्रतीर्थे जितेन्द्रियः दृष्ट्वा सकृद्धरिं देवं सर्वपापैः प्रमुच्यते। इति सकलगुणाब्धिध्येयमूर्तिश्चिदात्मा हरिरिह परमूर्त्या तस्थिवान्मुक्तिहेतोः तमिह बहुलभक्त्या चक्रतीर्थाभिषेकी वसति सुकृतिमूर्तिः योऽर्चयेद्विष्णुलोके। इति श्रीस्कान्दे महापुराणे 81 संहितायां द्वितीये वैष्णवखण्डे अयोध्यामाहात्म्ये विष्णुहरिमाहात्म्यवर्णनं नाम प्रथमोऽध्यायः।